तर्हि भवन्तः तत् सूत्रं द्रष्टुं शक्नुवन्ति। तत्र शतशब्दात् किं भवति? शत इति संख्या तत्र अभिधेयः न भवति। तत्र शतशब्दात् प्रत्ययद्वयं ठन् प्रत्ययः अनन्तरं पुनः यत् प्रत्ययः च इति प्रत्ययद्वयं तत्र भवति। तदेव वस्तुतः 1686 इति सूत्रसंख्या। तौ एव प्रत्ययौ अत्रापि शतशब्दात् तौ एव प्रत्ययौ शतस्य विकारः इत्यर्थेपि भवति। शतस्य विकारः इत्यर्थेपि यदि शतशब्दात् यत् प्रत्ययः भवति चेत् शक्त्यः इति रूपं भवति। शतशब्दात् ठन् प्रत्ययः भवति चेत् शतिकः इति रूपं भवति। एवं रूपद्वयं किं किमस्ति? शतस्य विकारः इत्यर्थे यत् प्रत्ययः भवति चेत् शत यत् शत य यस्य इति च इति अकारलोपः शत य शत्य। शतशब्दात् ठप् प्रत्यय ठन् प्रत्ययः भवति चेत् ठप् प्रत्ययस्य इक इति आदेशः शत इक यस्य इति च इति अकारलोपः शतिकादिवृद्धिः न भवति ठन् अस्ति इति। अग्रिमं सूत्रम् उष्ट्राद् वुञ् इति अग्रिमं सूत्रम्। उष्ट्राद् वुञ् उष्ट्रशब्दः उष्ट्राद् तत्र किं भवति? अहमेव मां पृच्छामि इव भासते। ममैव ध्वनिः श्रूयते पुनः। आम्, उष्ट्रशब्दः उष्ट्रस्य अवयवः अथवा उष्ट्रस्य विकारः इत्यर्थे उष्ट्रशब्दात् वुञ् प्रत्ययः भवति। वुञ् प्रत्ययः भवति। तद् वस्तुतः वयं पूर्वं पठितवन्तः न एकं सूत्रं यदा यदा आरम्भे प्राणी औषधि इत्यादि किमस्ति? प्राणी औषधि वृक्ष इत्यादि शब्देभ्यः किं भवति इति अन्य प्रत्ययः भवति इति तस्य अपवादः अस्ति इदं सूत्रं। यदा अवयवे च प्राण्योषधिवृक्षेभ्यः इति यत् सूत्रमस्ति तस्य तस्य प्रत्ययस्य अपवादः अस्ति। एषः प्रत्ययः किं वुञ् प्रत्ययः, अन्यथा तद् प्राणी अन्य प्रत्ययः भवितुमर्हति स्म। उष्ट्रमिति उष्ट्रः इति प्राणिवाचकशब्दः अस्ति खलु, तर्हि अन्य प्रत्ययेन भाव्यं तत्र। तस्य किं भवति? तस्य एतत् किं तस्य अपवादरूपेण एकनिमेषः। वुञ् प्रत्ययः भवति तस्य अपवादरूपेण। तेन किं भवति? तत्र मम नेत्रपीडा भवति। वुञ् प्रत्ययः भवति चेत् किं भवति? औष्ट्रकः इति भवति। तत्र वुञ् प्रत्ययः भवति चेत् युवोरनाकौ इति अक आदेशः भवति। तर्हि उष्ट्रस्य अवयवः विकारः इत्यर्थे उष्ट्रस्य अवयवः विकारः इत्यर्थे उष्ट्रशब्दात् वुञ् प्रत्ययः बु बु इति उष्ट्रबु बु इत्यस्य स्थाने अक आदेशः भवति। उष्ट्र अक आदिवृद्धि औष्ट्र अक यस्य इति च इति अकारलोपः औष्ट्रक इति भवति। औष्ट्रक इति भवति। अग्रे पश्यामः उमोर्नयोर्वा इति। उमोर्नयोर्वा इति सूत्रम्। उमोर्नयोर्वा इत्युक्ते उमोर्नयोः वा इति द्विपदं सूत्रम्।
उमोर्नयोर्वा इति उमा अनन्तरम् ऊर्ण इति शब्दद्वयम् उमा ऊर्ण इति उमोर्णौ ऊर्णा इति उमोर्णे इति भवति स्त्रीलिङ्गे उमा इति कश्चन काचित् कश्चन सस्यविशेषः अस्ति उमा इत्युक्ते कश्चन सस्यविशेषः पश्यतु अत्र अस्ति मनोरमायां पश्यतु उमा वुञ्यति उमोर्ण अत्रापि वुञ्यति अनुवर्तते उमा इति सस्यविशेषः इति पश्यतु अत्र अमरकोशः अस्ति उमा स्यात् अतसि क्षुमा इत्यमरः उमायाः विकारः अवयवः वा इत्यर्थे अथवा ऊर्णस्य तत्र अवयवः इति ऊर्णायाः इति उच्यते ऊर्णा इति शब्दः स्त्री किं भवति एताभ्यां शब्दाभ्यां विकल्पेन किं भवति विकल्पेन अयं प्रत्ययः वुञ् प्रत्ययः भवति विकल्पेन वुञ् प्रत्ययः भवति अन्यथा किं भवति अन्यथा उमा शब्दात् अण् प्रत्ययः भवति ऊर्ण शब्दात् अञ् प्रत्ययः भवति अन्यथा अर्थात् वैकल्पिक वुञ् अस्ति वैकल्पिकः वुञ् प्रत्ययः तत्र वुञ् प्रत्ययः भवति चेत् औमकम् और्णकम् इति रूपद्वयम् अनन्तरं यदि वुञ् प्रत्ययस्य अभावपक्षे पूर्व उमा शब्दात् यथाक्रमम् अण् प्रत्ययः भवति अनन्तरम् ऊर्ण शब्दात् तत्र अन्य प्रत्ययः भवति रूपे भेदः नास्ति तर्हि एकैकं रूपं पश्यामः वयं तत्र प्रथमं रूपमस्ति किम् औमकम् इति रूपं पश्यामः औमकम् इत्युक्ते तत्र उमायाः अवयवः विकारः इत्यर्थे उमा शब्दात् वुञ् प्रत्ययः भवति वुञ् प्रत्ययस्य अक आदेशः आदिवृद्धि औमा अक यस्य च इति अकारलोपः तर्हि तत्र औमक इति रूपं भवति यदि एकं रूपं वुञ् प्रत्यय अभावपक्षे तु किं भवति तत्र अण् प्रत्ययः भवति चेत् औत्सर्गिकः अण् प्रत्ययः तस्य विकारः औत्सर्गिकः अण् प्रत्ययः तर्हि औमम् इति रूपं भवति इति उमायाः विकारः वस्तुतः यदा औम इति शब्दः किं भवति सिल्क् इति तस्मिन् अर्थे प्रयुज्यते औम शब्दस्य प्रयोगः सामान्यतः किं वदति रेशम इति वदति वा रेशमी इति किमपि वदति तद् हिन्दी भाषायां न जानामि तथा तस्मिन् अर्थे औम इति प्रयोगः भवति पुनः द्वितीयः शब्दः अस्ति किम् अस्ति और्णकम् ऊर्ण इति शब्दः तस्मादपि एवमेवं भवति ऊर्ण शब्दात् वुञ् प्रत्ययः भवति चेत् और्णकम् इति रूपं भवति अनन्तरम् ऊर्ण शब्दात् अन्य प्रत्ययः भवति चेत् और्णम् इति रूपं भवति तद् स्पष्टम् अग्रिमं सूत्रम् एण्याठञ् इति अग्रिमम् एण्याः अवयवः विकारः वा इत्यर्थे किं भवति एणी शब्दात् ठञ् प्रत्ययः भवति इत्यर्थः एणी शब्दात् ठञ् प्रत्ययः भवति एणी इत्युक्ते किं भवति किं वदति एणी इत्युक्ते मृगः एणी इति हरिणी अस्ति एणी एणः इति वदति पुल्लिङ्गे एणी इति एणाङ्गलोचने इति साहित्ये प्रयोगः अस्ति एणाङ्ग
एणाङ्गलोचना इति एणाङ्गलोचना इति तत्र एणाङ्गवदने इति प्रयोगः एणाङ्गः चन्द्रः किमर्थम् एण इति हरिणः हरिणस्य एक चिह्नमस्ति खलु चन्द्रमण्डले ते केचन वदन्ति तत्र हरिणः इति केचन वदन्ति चन्द्रमण्डले शशः इति उभयदापि भवति यदा काव्येषु तथा दृश्यते चन्द्रमण्डले कश्चन कलङ्गः तर्हि तस्य वदति तत्र हरिणस्य दृश्यचित्रमस्ति तदिति केचन वदन्ति शशस्य चित्रमस्ति तदिति तर्हि मृगपक्षे तु एणाङ्गः इति वदति एणः तत्र अङ्गरूपेण अस्ति इति एणाङ्गः तर्हि तादृश मुखमस्ति यस्याः सा एणाङ्गवदना इति अस्ति पुनः एणाक्षी इति प्रयोगः किमर्थम् एणाक्षी इति यत् सर्वं काव्येषु दृश्यते एतानि पदानि यस्याः नेत्रे नेत्रं न एकनेत्रम् एवम् अपरनेत्रं भिन्नं भवति चेत् न चलति नेत्रे अन्यथा एकनेत्रं हरिणस्यैव भवति अपरनेत्रं सिंहस्यैव भवति चेत् कः लाभः तर्हि नेत्रे द्वे अपि यस्याः हरिणस्यैव भवति सा एणाक्षी इति उच्यते एणाक्षी मृगाक्षी इत्यादि तर्हि एवम् एणी इति शब्दः हरिणी इत्यर्थे एणी इति शब्दः एण्याः अवयवः वा विकारः इति ऐणेयम् इति शब्दः ऐणेयम् ठक् प्रत्ययः ठक् प्रत्ययस्य ए आदेशः तत्र सूत्रार्थः तु स्पष्टः एणी शब्दात् किं भवति एणी शब्दात् स्त्रीलिङ्गात् तर्हि अयम् एण्याः इति स्त्रीलिङ्गनिर्देशः तेन कारणेन पुल्लिङ्गशब्दात् एतत् न भवति यदि उभयता भवति चेत् पुल्लिङ्गशब्दस्य एव आचार्यः प्रयोगं करोति यदि पुल्लिङ्गे एण इति करोति चेत् वयं जानीमः तत् पुल्लिङ्गे स्त्रीलिङ्गे अपि भवति इति स्त्रीलिङ्गप्रयोगेण किं ज्ञातव्यम् अस्माभिः आचार्यस्य मतं स्पष्टं किम् अद्य बहु डिस्टर्बेन्स् अस्ति द्रष्टुमेव न शक्नोमि अत्र अस्तु तर्हि भवन्तः कुर्वन्तु कथमस्ति तत्र एणी इति शब्दः ठक् प्रत्ययः एणी ठक् अनन्तरं तत्र ठ इत्यस्य ए आदेशः तर्हि एणी एय यस्य इति च इति इकारलोपः एण एय एणेय इति रूपं भवति एणेय इति रूपं भवति रैट् तत्र विशेषः नाम ऐणम् इति रूपं भवति यदा तत्र आचार्यस्य स्त्रीलिङ्गप्रयोगनिर्देशः एण्या इति तेन किं ज्ञातव्यं यदि एणी इति स्थाने तस्य पुल्लिङ्गशब्दस्य प्रयोगः भवति चेत् ततः अयं प्रत्ययः न भवति ततः अण् प्रत्ययः भवति तर्हि एणस्य विकारः तु ऐणं भवति एणस्य विकारः तु ऐणं भवति एणस्य विकारः इति अर्थे अवयवः इत्यर्थे ऐणम् इति शब्दः भवति रैट् अग्रे गोपयसोर्यत् इति अग्रिमं सूत्रम् गोपयसोर्यत् स्पष्टमस्ति गोशब्दात् अनन्तरं पयस् इति शब्दात् यत् प्रत्ययः भवति तस्य विकारः इत्यर्थे अवयवः इत्यर्थे यदा वयम् एतत् प्रसिद्धं शब्दं गव्यम् इति पञ्चगव्यम् इत्यादिकं वयं वदामः गव्यम् इति शब्दः यत् प्रत्ययान्तः गोशब्दात् षष्ट्यन्त गोशब्दात् पयस् इति शब्दात् च विकारः अवयवः इत्यर्थयोः यत् प्रत्ययः स्यात् इति सूत्रार्थः यत् प्रत्ययः गोशब्दात् पयस् शब्दात् च तस्य विकारः अवयवः इति तर्हि गोः विकारः गव्यं यदा दुग्धं वा भवतु
दही वा भवतु, दधि वा भवतु, घृतं वा भवतु, तत्सर्वं गव्यं। परन्तु यदा गोः पुरीषम् इत्यर्थे मयमस्ति, गोमयमस्ति, तद् गव्यम् इति केटगरी मध्ये न भवति। एषः भेदः ज्ञातव्यः। तद् वयं ह्यः दृष्टवन्तः। गोः पुरीषे इति तत्र गोबर् इत्यर्थे गोमयं भवति, गव्यं न भवति। तदपि वस्तुतः अवयवः रूपेण अस्ति खलु, ततः ततः एव भवति, परन्तु गोमयम् इति प्रयोगः भवति। अन्यत् सर्वं गव्यं। गव्यं गोपयसोः यत्, तर्हि गोः अवयवः इत्यर्थे, विकारः अवयवः इत्यर्थे गोयत् वान्तोयि प्रत्यये इति सूत्रं स्मरतु। वान्तोयि प्रत्यये इति सूत्रेण अवादेशः भवति। गो या वान्तोयि प्रत्यय अवादेशे गव या गव्यं, गव्या सुप्रत्ययमादेशे पूर्वरूपे गव्यम् इति रूपं भवति। गव्यम्। पयस्, पयस् इति शब्दात् एवं भवति। पयस् इति शब्दादपि किं भवति, पयस्यम् इति रूपं भवति। पयसः विकारः, पयस्यम् इत्युक्ते पायसम् इति उच्यते। घीर्, घीर् भवति खलु, तत् पयस्यम् इति उच्यते। पयस्यम्। पयस्यत् इति वदति। वस्तुतः इतोपि एकं सूत्रमस्ति। गोरजादिप्रसङ्गे यत् इति एकं सूत्रमस्ति। गोरजादिप्रसङ्गे यत् इति एकं सूत्रमस्ति। तेन सूत्रेणापि तत्र यत्तु प्रत्ययः भवितुम् अर्हति चेत् पुनः गोशब्दात् यत्तु प्रत्ययस्य का आवश्यकता इति एकः सर्वत्र गोरजादिप्रसङ्गे मनोरमायां विवरणमस्ति। कारणं भवन्तः अपि अग्रे कदाचित् एतत् सूत्रम् इदानीं पठितवन्तः वा अथवा अग्रे पठेयुः न जानामि, यदा कदापि एनिवे तत्र। तर्हि पुनः किमर्थम् एतत् सूत्रम् इति पृष्टे सति तस्य उत्तरमस्ति, तत्र एक पाक्षिकमयट् भवितुम् अर्हति। तत्र अस्य मयट् वैतयोर्भाषायाम् इति एकं सूत्रमस्ति। मयट् वैतयोर्भाषायाम् इति तत् सूत्रम् अग्रे वयं पठामः। अग्रे वयं पठामः 4.3 न मयट् वैतयोर्भाषायाम् इति सूत्रम् आगतं स्यात्, पृष्ठतः गतं स्यात् इति मन्ये इदानीं। तर्हि तेन सूत्रेण यद् मयट् भवति तस्य पाक्षिकमयट्, तस्य तत् अभवत्, तत् सूत्रम् अभवत्। मयट् वैतयोर्भाषायाम् इति सूत्रम् अस्माभिः ह्यः परह्यः पठितवन्तः। रैट् रैट्। तर्हि तत्र पाक्षिकमयट् भवति, तस्य बाधनार्थम् एतस्य सूत्रस्य आवश्यकता अस्ति इति तत्र एवं तदेव उक्तं। मयट् वैतयोः इति पाक्षिकमयटः बाधनार्थम् इदं सूत्रम् इति। गोपयसोर्यत् इति गव्यं पयस्यम्। अग्रिमं सूत्रं द्रोश्च। द्रोश्च, द्रोः च किं भवति, द्रोः च कः प्रत्ययः भवति, यत् प्रत्ययः भवति। द्रु इति कश्चन वृक्ष, द्रु इति वृक्षः, द्रु इति शब्दः वृक्षः। भवन्तः जानन्ति द्रु, कल्पद्रु इत्यादि प्रयोगः अस्ति खलु। कल्पवृक्षः इत्यर्थे कल्पद्रु इत्यादि तत्र प्रयोगः अस्ति। द्रु इति शब्दस्य अर्थः वृक्षः इति। वस्तुतः भवन्तः इदानीं पश्यतु, तर्हि द्रव्यम् इत्युक्ते किमस्ति? द्रोः अवयवः द्रव्यम् इत्यपि, द्रव्यं भिन्नार्थेपि द्रव्यमस्ति, द्रोः अवयवः इत्यर्थेपि द्रव्यम् इति शब्दः अस्ति। पश्यतु, द्रोः, द्रुः वृक्षः, तस्य विकारः अवयवः इति विषयद्वयं। द्रुः अवयवः वा विकारः इत्यर्थे तत्र किं भवति, तत्र तस्मात् कः प्रत्ययः भवति, यत् प्रत्ययः भवति। द्रु अ, तत्र और गुणः इति सूत्रेण गुणः,
ऊर्गुणः इति सूत्रेण गुणः तर्हि द्रोय वान्तो इ प्रत्यये अवादेशः अवादेशः तत्र तर्हि द्रव इति भवति द्रवयं द्रव्यम् इति भवति द्रवयं द्रव्यम् इति सुप्रत्यये यत् सुप्रत्यये अमादेशे पूर्वरूपे द्रव्यम् इति भवति अद्य अग्रिमसूत्राणि एवमेवं बहु सरलसूत्राणि भवन्ति तदा वयं शीघ्रं गन्तुं शक्नुमः इति अस्तु